हिमकुन्देन्दुरोचिषां कदम्बमालां विप्राणामापादत्तरलम्बिनीम् अनाद्यन्तो पराधीनस्वाधीनभुवनत्रयः जयत्यविरतो व्याप्तविश्वः कालो विनायकः। शास्त्रदृष्ट्या तु उपदेशो वामदेववत् तस्य अत्र एवं वर्तते प्रसंगः। गर्भ इव सन् वामदेवः विवेदिरे अहं सूर्यः अहं मनुरभवम् अहं सूर्यः इत्यादिवत्। सुजात एव सार्वात्म्यं तस्य आसीत् वामदेवस्य। एवमेव शुकादीनां शुकविषयेपि एवमेव भवति। तर्हि एषाम् उपदेशः वामदेवः अपि केनचित् उपदिष्टः आत्मज्ञानं प्राप्तवान्। तद्वद् शुकः अपि तत्र उच्यते शुकादीनां मोक्षश्रवणं तु अर्धवादमात्रम्। शुकदेवः क्वचित् जनकस्य सकाशात् क्वचित् शिवस्य सकाशात् आत्मज्ञानं प्राप्तवान्। शुकदेवस्य प्रसंगे तत्र शुकरहस्योपनिषत् इति नामधेयः कश्चित् ग्रन्थः वर्तते। तत्र शुकदेवः भगवता व्यासेन शिवस्य पार्श्वे नीतः, शिवेन उपनीतः शुकदेव। शिवः तं गायत्रीमन्त्रं न उपदिदेश, किन्तु साक्षात् प्रणवार्थं महावाक्यम् एव उपदिष्टवान्। तो एवम् उपदेशः तत्र शास्त्रदृष्ट्या उपदेशः तत् अर्थवादमात्रं भवति। इमे जात एव स्वसंविदाकारे परब्रह्मणि इमे जात एव निष्ठिताः, तेषाम् अर्थवादः प्रबोधः तत्सर्वं भवति अर्थवादः। ये सकृत विभातः अपि आत्मा पुनः बारं तस्य आवृत्तिः न भवति। अतएव जात एव जीवन्मुक्ताः सन्तः वामदेवादयः येषाम् अर्थवादः न भवति। येषाम् पुनः कश्चित् चैतन्यस्य न किं गुरोः चितेः चिन्मात्रस्य कश्चित् अन्यः गुरुः न भवति। यत्र चिति जडत्वं सम्पृक्ष्यते तत्र भवति गुरुशिष्यादिभेदः। अत्र अस्माभिः किम् अधीतमासीत् ब्रह्मणः सार्वात्म्यं जडाजडप्रपञ्च सार्वात्म्ये या काचन विप्रतिपत्तयः आसन्। आदौ ब्रह्मणः जडाजड प्रपञ्चस्यात्मत्वे शरीरत्वे जडाजडप्रपञ्चशरीरत्वं निषिध्य तदनन्तरं जीवस्य प्रवेशयितुम् अशक्या किमासीत् भवता स्मर्यते? तत्र चिह्नितं न वा तिम्मं मणिजी? न सन्ति क्यों? मम ध्वनि तत्र न आयात्? जी जी आया थी स्वामीचरण। अच्छा, उपास्याकार परिग्रह तस्य परिच्छेद असंभवात्। उपास्यत्वम् उपासकः उपास्य इति भेदाग्रह पूर्वकम् एव उपासना भवति। आत्मा किं वदति आत्मेत्येव उपासीत, मन एव इत्युपासीत। तत्र उपास्य उपासक भेदे सति एव उपासना भवति। तत्र उपास्यत्वम् किं वदति उपासकानां उपकाराय ब्रह्मण रूप कल्पना इति
तत्र ब्रह्मणि रूपकल्पना ब्रह्मणा एव क्रियते। तत्र मन्दमध्यानाम् उपकाराय तं किमपि अवरं सगुणं साकारं वा रूपं धृत्वा तं आत्मानम् आविष्करोति। यतो हि ते निर्गुणे और अव्याकृते मनः चेतांसि आधातुं न शक्नुवन्ति। मुक्तौ अतः मुक्तश्च शक्तिव्याप्त्या एव विश्वमधिष्ठाय नियच्छति इति न क्वापि अतिव्याप्तिः। तस्माद् उपास्यत्वेन उपक्रमगतं ब्रह्म एव मनोमयत्वादि धर्मकं न च मनोमयत्वादि संसारिणो लक्षणम्। मनोमयत्वादिकं संसारिणः लक्षणानि सन्ति उपास्याकार परिग्रहात् अस्य परिच्छेद संभवात्। यद्यपि शुद्धस्य ब्रह्मणा अप्राणो यमनो अशुद्रः अशुद्धमकायम प्रणमस्नाविरघुम् इत्यादिभिः अशरीरित्वं मनादिभ्यः परतरत्वम् अतीतत्वं ब्रह्मणः प्रोक्तं तत् केवलं भवति शुद्धस्य ब्रह्मणः। स एव यदानीम् उपास्याकारतां प्राप्तः तदानीं तस्य मनोमयत्वादिकम् उपास्याकारपरिग्रहात् तस्य परिच्छेद संभवात् परिच्छेद एवं उच्छेदः सत् परिच्छेद संभवात् तस्य परिच्छेदः संभवति। तज्जलानिदं सर्वम् इत्यादि भाष्ये विधेयस्य पश्चात् निर्देशव्यस्य प्रथम निर्देशः सर्वं खल्विदम् इति इत्यादि व्याख्ये श्रुत्यनुसारेण प्रसिद्धिद्योतकस्य खलु शब्दस्य ब्रह्मान्वयतया योजनं ब्रह्मण उद्देश्यत्वज्ञापनाय। ब्रह्मपर्यन्तं सर्वं खल्विदं ब्रह्मपर्यन्तं भवति उद्देश्यत्वावच्छेदकत्वम्। अत एव हि आकाशो वै नाम रूपयोर्निर्वहिता इति श्रुत्यन्तरे वै नाम इति। अग्रे पठ्यतां शिवमणि किञ्चित्। आकाशो वै नाम रूपस्य कस्मिन् पृष्ठे अस्ति स्वामिचरणः? यः तु अस्ति संसारिणः अत्रैव अच्छा ये इतः तावत्पर्यन्तं विचारितं स्वामी। अच्छा इतः पठ्यताम्। एवं परमेश्वरस्य सर्वप्रपञ्चशरीरकत्वे लक्षणमुखेन सिद्धे अग्रे किमस्ति? लक्षणमुखेन सिद्धे साधुषु इव असाधुषु अपकारीषु अपि परमेश्वर शरीरत्व भावना द्वेष निग्रह बुद्ध्यादि त्यागोपयोगिनी कार्येपि सत्ये साधौ चेति गाधारूपेण श्लोकेन दर्शितम्। एवं प्रपंच परमेश्वरयोः शरीर शरीरी भावे सति यथा परमेश्वरः पूजया तुष्यति एवं प्रपंचानुग्रहेण परमेश्वरः तुष्यति इति चिन्तयितुं वृक्षस्य मूलशेकेन इति श्लोकेन दृष्टान्त उपन्यस्तः। लिंगपुराणादिषु परमेश्वर मूर्त्यष्टक परिगणन अधीतम् अग्रे सार्यताम्। अतः सर्वकारकत्वात् ये भाष्यम् इतः भाष्यम् अतः सर्वकारकत्वात् ब्रह्मणः सर्वं ब्रह्म इति शान्त उपासित इति समञ्जसमेव। तस्माद् उपास्यत्वेन उपक्रमगतं ब्रह्मैव मनोमयत्वादिधर्मकं न च मनोमयत्वादिकं संसारिणो लक्षणम् उपास्याकार परिग्रहाद् अस्य परिच्छेद संभवात्। अस्य विच्छेदः परिच्छेद संभवात्।
अस्य परिच्छेद उपास्याकारतया मन इत्यादिः तत्र अंतःकरण सम्मिन्नं ब्रह्म एव उपास्याकारतां प्राप्तः इत्येव ऊहनीयम्। अंतःकरण अनवच्छिन्नस्य मनादि संपर्क अंतःकरणातीतस्य उपास्यत्वं न संभवति। संभवति वा? न संभवति। तत्र तु समनस्य आगमशास्त्रे वयं पठामः। समनस्य एव समन्यां पाशजालैः किं पाशजाल सहस्रैर्निबद्धः जीवः अणुतां प्राप्नोति, पशुतां प्राप्नोति। तत् पाशजाल अंतःकरण अवच्छिन्नेन अद्यः अपि द्विप्रकारा वृत्तयः भवन्ति। एकस्तु भवति वृत्ति विशेष्यत्व भावना, वृत्ति अविशेष्यत्व भावना। अंतःकरणावच्छिन्नत्वे सत्येव वृत्ति विशेष्यत्व भावना सिद्ध्यति। निरुद्धवृत्ताकस्य निरुद्धचित्तवृत्ताकस्य वृत्तीनाम् अभावे अंतःकरणाभावे तत्तु स्वप्रकाशात्मा एव साक्षात्कारः भवितुमर्हति। स्वसंविदाकारतया स्वात्माभेदेन वा अभ्युपगमः भवति। उपास्याकारतां तादृशः शुद्धः ब्रह्म न भवति। तत्र उक्तं गौडपादाचार्येण उपासनाश्रितो धर्मो जाते ब्रह्मणि वर्तते प्रागुदुपत्तेरजं सर्वं तेनासौ कृपणः स्मृतः। तो उपास्य ब्रह्मणः केवलं जगज्जन्मादि हेतुत्व तत्र सदादि विशिष्ट एव उपास्याकारतां प्राप्नोति। अत एव अस्य पदच्छेदः किम् अस्य पदच्छेदः किमासीत्? परिच्छेद संभवात्। तत्र परिच्छेद संभवात् इति पदच्छेदः समीचीनं प्रतीयते। कथं? परिच्छेद असंभवात् वा? कथं रामचंद्र महोदय? आचार्य सगुण पक्षे तो परिच्छेद संभवाद इत्येव अर्थः समीचीनः। यतो हि मनसा पदाकारतायां सत्यां तादृश रूपेण परिच्छेदः संभवति। निर्गुणस्य तु परिच्छेदः न भवति स्वात्माकारतया प्रतीयमानत्वात्। परिच्छेद असंभवात् इति पदच्छेदे तु दीर्घः स्यात्। परिच्छेदः असंभवात् इति पाठः भवितुमर्हति। एवम् आकाश वै नामरूपस्य निर्वहिता। ये ह्यः अस्माभिः मीमांसितं मनोमय प्राणशरीराः इत्यादीनां प्रथमान्तानां तत्पदोपात्त जीव विशेषण समर्पकतया अन्वयः। किन्तु सक्रतुं कुर्वीत इति अनूदित सारवात्म्य ब्रह्मोपासनां प्रति प्रकार समर्पकतया आश्रिते गुणे शक्यं तद्विरोधी गुणान्तरम् इति गुणाधिकरणोक्त न्यायात्। गुणाधिकरणे किं वर्तते? आश्रित गुणे शक्यं तद्विरोधी गुणान्तरः न शक्यम्। एवं विहापि ब्रह्मरूप उपास्यावरुद्धायाम् उपासनायां उपास्यांतर प्रवेशो न संभवति इत्यर्थः। यदुक्तम् एतावता ब्रह्मणः अशरीरत्वपक्षे मनोमयत्वादिधर्मकत्वम् अत्र निरसितं। शान्त इत्यनेन रागद्वेषादि वर्जिते नैव तज्जलानिति शान्त उपासीत। और इदानीं जीव इति स्यात् क्रतुमयस्य जीवस्य प्रस्तुतत्वात् मनोमयो जीव इति। मनोमयः इति ब्रह्मणः अंतःकरण अनवच्छिन्ने अंतःकरण संभिन्नत्वे सति अंतःकरण संभिन्नं जीव एव अत्र अभिप्रेतम् इति चेत् तच्च पक्षः अत्र निराक्रियते। सप्रतुं कुर्वीत मनोमय प्राणशरीर इत्यादीनां प्रथमान्तानां नत्पदोपात्त जीव विशेषण समर्पकतया अन्वयः। किन्तु सक्रतुं कुर्वीत इति अनूदित सारवात्म्य ब्रह्मोपासनां प्रति प्रकार समर्पकतया एतमितः प्रीत्या विसंभवितास्मि इति एतदनन्तरम् इति करणबलात् अनेन प्रकारेण क्रतुं कुर्वीत इति अन्वय
प्रतीतेः तथान्वये सत्येव स एष स य आत्मा अंतर्हृदय इति वाक्य सामंजस्यत्वात् च तस्य उपासना प्रकाराभिनव अभिनयपरत्वं विना बिना स्वतंत्र श्रुति वाक्यत्वे मा इति अस्य अन्वयस्य आञ्जस्य भावात् म इत्यस्य अत्र अन्वयः असमञ्जसः तस्य उपासना प्रकार अभिनयपरत्वं किम् अंगुल्यादि निर्देशेन एष म आत्मा इति मकार इत्यादिभिः अंगुल्यादि निर्देशेन अभिनयेन यह म आत्मा मदीयः आत्मा अंतर्हृदय इति वाक्यानां त्रिः पाठस्य सर्वकर्म सर्वकाम इत्यादि वाक्यानां त्रिः पाठस्य प्रापणीयं प्रथम अग्रे किमस्ति प्रथमं महः चतुर्विंशं द्वितीयं चकारो अभिप्लवा षडः एव एकः पृष्ठ्यः षडहस्य मासस्य द्वितीयः स तृतीयस्य चतुर्थः स पंचमस्त्रयोभिप्लवाः षडः एकः पृष्ठ्यः षडः इत्यादौ गावामयं गावामयनिकाः कृप्तिवाक्ये अभिप्लव षडहादि शब्दानाम् असलितपाठस्य तत्र स्थाने षडहादि अनुष्ठानाभ्यासार्थत्वेनैव तत्र स्थाने हृदयान्तर्वर्तित्वादि अनुसन्धानाभ्यासार्थत्वेन सार्थक्यात् तेषां वाक्यानाम् उपास्ये तत्तद्धर्मसद्भावमात्रबोधकश्रुतिवाक्ये तद्वैयर्थ्यात् तत्र जीवत्वं किं वर्तते तत् प्रतिशिष्टवाक्य ब्रह्मावरुद्धायाम् उपासनायाम् अवान्तरप्राप्तस्य जीवस्य प्रवेशयितुम् अशक्यत्वात् यथा विश्वे देवा अवरुद्धायाम् आमिक्षायां वाजिनां न प्रवेशः अतो ब्रह्मैव मनोमयत्वादिधर्मत्वेन उपास्यम् इति एतावता जीवत्वं निरस्तम् उपक्रमगतं ब्रह्मैव मनोमयत्वादि विशिष्टम् इत्युक्ते अवान्तरसिद्धस्य जीवस्य प्रसंगो अनर्थकः स्यात्। तो ये जीव एव इति प्रसंगः कुतस्मात् आगतः विषयरहितम् उपासनं विधातुं शक्यम् उपासनानुवादे तदविधानमात्रस्य उपजीव्यत्वात् विषयरहितम् उपासनं विधातुं शक्यं येन उपासनविधानोपयुक्तं विषयसर्पणम् इति अत्र आत्मेत्युपासीत इति आत्मन्येवात्मानम् अनुपश्येत इत्यादिवति ईदृशानां वाक्यानां का गतिः स्यात् तो तत्र एतेषाम् उपासीत तत्र उपासीत इति पदं गौणम् और जानीयात् इति अस्मिन् अर्थे उपासीत इति पदस्य अर्थः गृह्यते। यतीव अग्निहोत्रं जुहोति होम मात्र विधानवत् उपासना मात्र विधानं विहित होमानुवादेन यत्र अग्निहोत्रं जुहोति अत्र जुहोति इति अत्र विधिलिङ्गं वर्तते लडर्थे लिङ्गर्थे लट् लिङ्गर्थे लट् तत्र अग्निहोत्रं जुहोति अग्निहोत्रं जुहुयात् एवं अर्थः स्यात्। होम मात्र विधानवद उपासना मात्र विधानं विहित होमानुवादेन द्रव्य विधानवद विहित उपासनानुवादेन उपास्य विधानं च तथापि सन्निधानेन उपास्य समर्पणं प्रथम प्रवृत्तत्व बलवद इति चेत न विषय समर्पणार्थ प्रमाणाभावं निश्चित्य हि अन्यार्थ सन्निधानतो विषयग्रहणम् अपेक्षणीयम्।
मूर्धनि तत्र श्रोतुं शक्यते वरदादिभिः? जी स्वामिचरण। अच्छा, अरे ये नेटवर्क न चलति स्म। स्पष्टम् आयाति स्वामिचरण। अच्छा जी, इदाग्रे पठनीयं भवता। प्रसङ्गः किं वर्तते? स खलु कुर्वीत कृतं क्रतुं कुर्वीत इत्यादिना अभिसंभवितास्मीत्यन्तेन प्रकृतोपासनम् अनुद्य मनोमयत्वादिगत तत्प्रकार समर्पणार्थ इति कारणान्वितेन वाक्यप्रमाणेन इति चेत् तर्हि वाक्यात् अन्यार्थसन्निधानस्य अतिदुर्बलत्वात् तेन ब्रह्मणः उपास्यतया अन्वयो न सिद्ध्येत। ब्रह्मणः उपास्यतया अन्वयः न सिद्ध्येत। तो यद्यपि यत्र उपास्य ब्रह्म जिज्ञास्य ब्रह्म इति अस्मदादीनां पक्षे तु उपास्य ब्रह्म जिज्ञास्य ब्रह्म इत्यनयोर्भेदः वर्तते, किन्तु विशुद्ध अद्वैत प्रक्रियायाम् उपास्य ब्रह्म नाम किमपि न भवति। कारण ब्रह्म न भवति, कार्य ब्रह्म न भवति, कारण ब्रह्म एव भवति एक जीववाद प्रक्रियायां। तथापि कैश्चित् स्वीक्रियते, तो तेषां पक्षम् अत्र तेषां पक्षम् अनुसृत्य तेषां पक्षे भवति उपास्यत्वम्। तो तत् निरस्तं ब्रह्मणः, शुद्धस्य ब्रह्मणः उपास्यत्वं न भवति। अर्थात् उपास्य ब्रह्म जगज्जन्मादि हेतुः सदादिविशिष्टः ब्रह्म उपास्यः भवति। तत्र उपासना अपि तन्तु ब्रह्मण नेदं यदिदमुपासति उपनिषत् वर्तते। केनोपनिषद कदाचित् अधीतं भवता? शिवं मणि त्रिपाठी जी। नाधीतं स्वामिचरण। यन मनसानुमनुते येनावृमनोमतं तदैव ब्रह्मत्वं विद्धि नेदं यदिदमुपास। तो मन इत्यादि परिच्छेद सहितः ब्रह्म उपास्य ब्रह्म ब्रह्म एव न भवति। तदेव ब्रह्मत्वं विद्धि नेदं यदिदमुपासि। यदिदं मन इत्यादि परिच्छिन्नं यज्जनाः साधारणतया अभ्युपासीनाः सन्ति, स तु ब्रह्म एव न भवति। विशुद्ध वेदांत प्रक्रियायाम् उपास्य ब्रह्म नाम किमपि नास्ति। उपासना अपि भाष्ये लिखितं भाष्यकारेण भगवता कठोपनिषद भाष्ये, उपासना अपि मनोव्यापार तस्य कार्यम् एव। ब्रह्मणः ब्रह्म कस्यचित् कर्मणः फलं न भवति। उपासना मनोव्यापारस्य प्रवाह चित्तवृत्तिः अविच्छिन्नतैलधारावत् प्रवाह तत् तेन ब्रह्मणः तेन ब्रह्मणः उत्पत्तिर्न भवति। ब्रह्म न प्राप्यते आप्यत्वाभावात्। पयादिवदाप्यत्वं ब्रह्मणः न भवति। अतैव उपास्यत्वं प्रायशः न निषिध्यते। तत्र केवलं यतो हि विक्षिप्तचित्तस्य समाधिरहितस्य साक्षात् ब्रह्मणः स्वात्माभेदेन अभ्युपगमे योग्यता न भवति। अतैव तत्र उपासनया चित्तवृत्ति एकाग्रतां सम्पाद्य कर्मणा अंतःकरणशुद्धिं सम्पाद्य तदनन्तरं स्वात्माभेदेन अभ्युपगमः इति साधारण पद्धति। किन्तु यावत् उपास्यत्वं ब्रह्मणः यावत् उपास्यत्वं तावत् तस्य शुद्ध ब्रह्मभावः न मन्यते। अत्र वादी प्रत्यवस्थितः तत्र उपास्यत्वं ब्रह्मणः न स्यात् मा भूत्, किन्तु जीवस्य तु अस्ति एव। जीवः तत्र अंतःकरणादि अवच्छिन्नत्वेन तत्र प्रवेशयितुं जीवस्य प्रवेशयितुम् अशक्यत्वात् यथा विश्वे देव अवरुद्धायां कामिकायां वाजिनां न प्रवेशः अतो ब्रह्मैव। अत एव तत्र जीवस्य तत्र प्रवेशः नास्ति। अतो ब्रह्मैव मनोमयत्वादि धर्मत्वेन उपास्यम्। उपक्रमगतं ब्रह्मैव मनोमयत्वादि विशिष्टम् इत्युक्ते अवान्तरसिद्धस्य जीवस्य प्रसिद्धो अनर्थकः स्यात् इति आशंकायाम् आह। अवान्तर सिद्धस्य जीवस्य अत्र उपास्यत्वम्, अत्र जीवस्य इति नाम अन्यस्य विशिष्ट जीवविशिष्टस्य। अत्र अन्तस्तद्धर्मोपदेशात् इत्यादिकरणे अस्माभिः अधीतम् अन्तस्तद्धर्मो आदित्य मण्डलान्तर्वर्ती हिरण्यमयः पुरुषः
जीवः वा कश्चित् जीवविशेषः वा यथा इन्द्रादीनामपि जीवत्वं सर्वत्र स्वीक्रियते वेदान्तसिद्धान्ते तु रामकृष्णादि अवताराणाम् अभिजीवत्वं मन्यते तो तेषां जीवत्वं वा यद्वा येषां जीवविशेषत्वं वा ब्रह्मपरमेश्वरत्वं वा इति अस्माभिः तत्र अन्तस्तद्धोपदेशात् इत्यस्मिन् मीमांसितं तद्वद् इहापि जीवत्वं न सिद्ध्यति जीवस्य प्रवेशयितुम् अशक्यत्वम् अशक्यः मनोमय इत्यादि अस्य उदाहरणम् आसीत् अग्निहोत्रं जुहोति न च विषयरहितम् उपासनं विधातुं शक्यम् येन उपासना विधानोपयुक्तं विषयसमर्पणम् इति तो तत्र उपासना ध्याने भवति ध्यातुः स्वरूपशून्यं तो शब्दस्य श्रूयतां विषयरहितस्य उपासना भवति तत्र उपास्य नाम स्यात् गुण स्यात् क्रिया स्यात् विशेषः स्यात् समवायः स्यात् सम्बन्धः स्यात् तर्हि एव तद्बुद्धिगोचरः भवति मनः तत्र नियोक्तुं शक्यते तर्हि एव तच्चित्तवृत्तीनां तस्य किं भवति वृत्ति व्याप्यत्वं भवति कस्यचिद् वस्तोः यस्य ब्रह्मणः एतानि न सन्ति तस्य उपास्यत्वम् अञ्जसैव निरस्तम् तथा च मनोमयत्वादिप्रकारेण किमुपासीत तद्विशेष्याकाङ्क्षायाम् आकाङ्क्षितविशेष्यसमर्पकम् अन्यार्थसन्निधानं वाक्यानुकूलत्वात् न वाक्येन बाध्यम् त्वत्र उपास्यं मनोमयत्वादिप्रकारेण किमुपासीत इति वीप्सायां तद्विशेष्याकाङ्क्षायां मन आदि उपहितस्य मन आदि विशिष्टस्य आकाङ्क्षायाम् विशेष्य समर्पकम् अन्यार्थसन्निधानं वाक्यानुकूलत्वात् न वाक्येन बाध्यम् तत्र मन आदि विशिष्टस्य उपासना अनेन वाक्येन न बाध्यं वाक्यानुकूलत्वात् न वाक्येन बाध्यं यद्यपि उपासना उत्पत्तिवाक्ये ब्रह्मण इव तदनुवादवाक्ये जीवस्यापि अन्यार्थसन्निधानम् अस्ति उपासना उत्पत्तिवाक्ये ब्रह्मण इव यथा उपासना उत्पत्तिवाक्ये ब्रह्म उपासना उत्पत्तिवाक्यं आत्मेत्येव उपासीत मनोब्रह्मेत्युपासीत इत्यादि वाक्येषु ब्रह्मण इव तदनुवादवाक्ये जीवस्य अपि अन्यार्थसन्निधानं वर्तते तथापि प्रथमश्रुतत्वात् उत्पत्तिवाक्यगतत्वात् च प्रथमं ब्रह्मान्वये सति ये श्रुति किं वर्तते सर्वं खल्विदं ब्रह्म अस्मिन् वाक्ये प्रथम ब्रह्मान्वये सति पश्चात् न जीवस्य अन्वयः शांत तज्जलान् इति शांतो उपासीत तो अत्र प्रथमे सर्वं खलु इति अग्रे स्थितं ब्रह्मपदं वर्तते तदनन्तरं अस्य अग्रिमे वाक्यांशे जीवस्य उल्लेखः नास्ति न जीवान्वयः इति युक्तम् उत्पत्ति विशिष्ट गुणावरोध वचनम् उत्पत्ति विशिष्ट गुणास्पज्जल जगज्जनमादि हेतु गुणस्य अवरोधः अविरोधत्वात् विशिष्ट गुणावरोधे सति तु श्रूयमाणं तद्विरुद्धं गुणान्तर स्वात्मसंगति योग्यं कर्मान्तरं गमयेत इति गुणाधिकरण न्यायः तो गुणाधिकरण न्यायेन कदाचित् जीवस्यापि उपास्यत्वं स्यात् तन्न यह तु नास्ति तथा कर्मान्तरावगतिः कथं नास्ति स्पष्टं जातं शिवमणि नहीं जी स्वामिचरणः किञ्चित् भवतु भवतां ध्वनिः कथम् आयाति जी अहं वदामि स्वामिचरणः तत्र हलो इदानीं श्रूयते जी वदामि स्वामिचरणः हाँ जी चैता अग्रे पठ्यताम् कुतः स्वामिचरणः अच्छा इतः तथापि प्रथमश्रुतत्वात्
यथा अग्रे ये तो मया पठितं प्रथम तथापि प्रथमत्वतत्वाद् उत्पत्तिवाक्यगतत्वाच्च प्रथमं ब्रह्मान्वये सति पश्चान्न जीवान्वय इति युक्तम् उत्पत्तिशिष्टगुणविरोधवचनम्। यद्यपि उत्पत्तिशिष्टगुणावरोधे सति तु श्रूयमाणं तद्विरुद्धं गुणान्तरं स्वात्मसङ्गतियोग्यं कर्मान्तरं गमयेत् इति ये गुणाधिकरण गुणाधिकरणन्यायः। यत् गुणाधिकरणन्यायेन अपि जीवस्य तत्र संगतिः नास्ति। कथं नास्ति? यतोहि तत्र जीवस्य उल्लेखः एव नास्ति अग्रिमे वाक्यांशे। जी। हेतु नास्ति तथा क्रमान्तरावगतिः जीवस्य आहत्य उपास्यत्वेन अभावात्। तस्माद् उत्पत्तिशिष्टगुणावरुद्धे कर्मणि न तद्विरुद्धगुणान्वय इत्येतावत्यन्वे। एतावती अंशे दृष्टान्ततया गुणाधिकरणन्याय उपन्यासः। तस्मात् अग्रे पठ्यते। जी। तस्मात् छान्दोग्याग्निरहस्ययोः सर्वात्मत्वेन उपक्रान्तं ब्रह्मैव मनोमयत्वादिगुणकम्। अतएव बृहदारण्यके शाण्डिल्यविद्यायां मनोमयोऽयं पुरुषो भाषत्यम् इत्यादिना मनोमयत्वादिगुणानां सत्यशब्दोक्तस्य सर्वात्म्यस्य च समुच्चयो दर्शित इति सर्वं समञ्जसम्। उत्तरसूत्रम् अवतारयितुम् आशङ्कते ब्रह्म एव इति। अयमाशयः सक्रतुं कुर्वीत इत्यत्र यथा क्रतुः अस्मिन् लोके पुरुष इति प्रकृतः पुरुषो निर्दिश्यते तन्निर्देशो न तद्विशेषणत्वेन फलविशेष तथा प्रीत्यमुष्मिन् लोके भवति यथा क्रतुरस्मिन् लोके पुरुषः प्रकृतः पुरुषः यथा अतः क्रतुः संकल्पः। क्रतुः यज्ञम् अपि यज्ञे वर्तते। अस्माकं भाष्ये तु क्रतुः संकल्पः। जी। अग्रे तन्निर्देशो जी। निर्देशो न विशेषणत्वेन फलविशेष प्रतिपत्ति अर्थः। तत्प्रतिपत्तेः फलविशेषविशिष्टत्वेन पूर्वं तस्य अप्रकृतत्वात् नापि अस्य गुणानुसारी फलं सामान्यं प्रतिपत्ति अर्थः। तत्प्रतिपत्तेः यथा क्रतुवाक्येनैव सिद्धत्वात् नापि उपासना कर्त्री पुरुष सामान्य प्रतिपत्ति अर्थः। उपासनायाः कर्तृव्यभिचारेणार्थादेव तत्सिद्धेः। अतः मनोमयत्वादीनां ब्रह्मविशेषणत्वे तन्निर्देशो अनर्थक एव स्यात्। तेषाम् उपासकपुरुषविशेषणत्वे तु विशेषणप्रतिपत्त्यर्थत्वेन सार्थको भवति। अस्ति हि अर्थसिद्धस्यापि विशेष्यस्य विशेषणप्रतिपत्त्यर्थो निर्देशः। यथा उमां तपस्यन् ऋजुनैव चक्षुषा इति तस्मात् जीवनिर्देशान् अनर्थक्यपरिहाराय मनोमयत्वादीनां अग्रे वर्तते। उमां सपश्यन् ऋजुनैव चक्षुषा। ये क्व वर्तते? शिवपुराणे अस्मिन् कस्मिन् किरातार्जुनीये इमां सपश्यन् ऋजुनैव चक्षुषा। पश्यामि संजय। पश्यतां क्व वर्तते? उमां सपश्यन् ऋजुनैव चक्षुषा। यथा उमां सपश्यन् विशेषण प्रतिपत्त्यर्थो अस्ति ह्यर्थसिद्धस्यापि विशेष्यस्य विशेषण प्रतिपत्त्यर्थो निर्देशः। विशेष्या कः? उमा। विशेषण प्रतिपत्तिः ऋजुना चक्षुषा। पश्यन्
ऋजुनैव चक्षु मां स पश्यन् ऋजुनैव चक्षुषा अस्य उत्तरार्थः यदि मिले न मिलति पश्यामि स्वामिचरणः। तस्मात् जीवनिर्देश अनर्थक्य परिहाराय मनोमयत्यादीनां मनोमयत्वादीनां तदविदेशणत्वम् अभ्युपगन्तव्यम्। मनोमयत्वादि विशेषणानां भावति नास्ति स्वामिचरणः। न वर्तते। तस्मात् जीवनिर्देश अनर्थक्य परिहाराय जीवन कदाचित् जीव इति उपासीत इत्यस्य जीव इति अर्थः कश्चित् न कुर्वीत तत् अनर्थकपरिहाराय मनोमयत्वादीनां तद्विशेषणत्वम् अभ्युपगन्तव्यम्। तो तस्य विशेष्यस्य विशेषणप्रतिपत्त्यर्थः निर्देशः भवति। यथा ये प्रसिद्धप्रयोगे दृष्टम् उमास पश्यन् ऋजुनीव चक्षुषा। ऋजुः सरलेन यद्वा तत्र ऋजुः भवति सारल्येन निश्चलेन चक्षुषा न प्राप्तम्। स्वामिचरणः कुमारसम्भवे अस्ति स्वामिचरणः। कुमारसम्भवे सम्पूर्णं साधितुं सम्पूर्णं वर्तते तस्मिन्। वदामि स्वामिचरणः क्षणे। उमां स पश्यन् ऋजुनैव चक्षुषा। अच्छा, विशेषणम् अत्र विशेष्यः भवति चक्षुः पश्यन् दृशिक्रिया विशेषणप्रतिपत्त्यर्थो निर्देशः न प्राप्तं वा? विधिप्रयुक्तां परिगृह्य सत्क्रियां परिश्रमं नाम वनीय चक्षणम् उमां च पश्यन् ऋजुनैव चक्षुषा प्रचक्रमे वक्तुमनुज्झितक्रमः। अच्छा, पुनः पठ्यताम्। विधिप्रयुक्तां परिगृह्य सत्क्रियां परिश्रमं नाम विनीय चक्षणम् उमां स पश्यन् ऋजुनैव चक्षुषा प्रचक्रमे वक्तुमनुज्झितक्रमः। प्रचक्रमे वक्तुम् मैसेज बॉक्स मध्ये में प्रेषितं। प्रयुक्तं परिगृह्य सत्क्रमं परिश्रमं नाम विनीय क्षणं क्षणं। जी। अच्छा, किञ्चित् अवलोक्यताम्। अस्मिन् विशेष्यविशेषत्व इति विशेष पक्षे कश्चित् प्रदीयते। विधिप्रयुक्तां परिगृह्य सत्क्रियां परिश्रमं नाम विनीय च क्षणम् उमां स पश्यन् ऋजुनैव चक्षुषा प्रचक्रमे वक्तुम् अनुज्झितक्रमः ये कस्मिन् प्रसंगे वर्तते? स्वामिचरणः अनुज्झितक्रमः इत्यस्य व्याख्या उचितपरिपाटिकः सन् इति मल्लिनाथेन कृतं स्वामिचरणः। ये कस्मिन् प्रसंगे वर्तते? तत्र प्रसङ्गः तु न ज्ञायते स्वामिचरणः। अत्र लिखितं विधिं सब्रह्मचारी यस्यां विधिप्रयुक्तां ब्रह्मणा सत्कृतः सन् परिश्रमं नाम विनीय चक्षणं वेक्षणमात्रे तस्य परिश्रमं विहाय विश्रान्तः तत्र उमां स पश्यन् ऋजुनैव चक्षुषा प्रचक्रमे उमाम् अवलोकयन् स अनुज्झितक्रमः क्रमप्रहाणं विना एव वक्तुं प्रचक्रमे तत्र प्रचक्रमे अस्मिन् उमां स पश्यन् ऋजुनैव चक्षुषा ऋजुना एव चक्षुषा उमाम् अपश्यन् अर्थात विशेष्यः भवति उमा और विशेषण प्रतिपत्तिः। अत्र विशेषण वक्तुम् अनुज्झितक्रमः प्रचक्रमे वस्य क्वासीद् उपासक विशेषणत्वे तु विशेषण प्रतिपत्त्यर्थत्वेन सार्थको भवति। अस्य उदाहरणं दीयते।
तथा च सति न अर्थसिद्धस्यापि विशेष्यस्य विशेषणप्रतिपत्त्यर्थो निर्देशः। विशेष्यः उमा अर्थसिद्धः अपि पश्यन् तत्र विशेषणप्रतिपत्त्यर्थो ऋजुनैव चक्षुषा इति निर्देशः। एवमेव अर्थः भवति। कथं जी जी गर्गजी अद्य न आगतः। जी अद्य न सन्ति स्वामिचरण। अच्छा, अस्य मल्लिनाथस्य टीकामयास्मिन् प्रेषितं स्वामिचरण मेसेज बॉक्स मध्ये। मल्लिनाथस्य टीका अपि प्रेषिता। नहीं, संपूर्णं न प्रेषितं स्वामी, अस्य श्लोकस्य व्याख्या। ओहो। स ब्रह्मचारी विधिना प्रयुक्तम् अनुष्ठितं सक्रियां पूजां गृह्य स्वीकृत्य क्षणं परिश्रमं च विश्रामं च विनीय नाम इति अपरमार्थे अथ उमां ऋजुनैव ऋजुचक्षुषा विलासरहितेनैव चक्षुषा पश्यन् क्रमोक्तिपरिपाटिका सन् वक्तुं प्रचक्रमे प्रारेभे। ऋजुनैव चक्षुषा तत्र विलासादि रागादिविहीनेन सरलेन चक्षुषा सरलेन यदा वटूनां चक्षुंसि भवन्ति एवं पश्यन्नपि, तो अत्र विशेषणं भवति सरलं चक्षु। विशेष्यः भवति उमां ऋजुनैव चक्षुषा पश्यन्। तस्मात् जीवनिर्देश अनर्थक्य परिहाराय तत्र जीवनिर्देश अनर्थक्य ऋजुनैव चक्षुषा वटुत्वात् ब्रह्मचारित्वात् तेन ऋजुनैव चक्षुषा अवलोकितम्। अत्र विशेष्य विशेषण प्रतिपत्त्यर्थो यः निर्देशः तादृशेन यहापि जीवनिर्देश अनर्थक्य परिहाराय मनोमयत्वादीनां तद्विशेषणत्वम् अभ्युपगन्तव्यम्। स्पष्टं भवति न वा? तथा च सति उपास्य गुणान्वयाद् अन्यार्थनिर्दिष्टस्यापि जीवस्य उपास्यत्वम् उपास्य भेदाद् उपासनान्यत्वं च भवत् अभ्युपगन्तव्यम् इत्याशंका निवारणार्थम् इदं सूत्रितं विवक्षितगुणोपपत्तेश्च। तो जीवस्य उपास्यत्वम् उपास्य भेदात् उपासना अन्यत्वं च भवत् अभ्युपगन्तव्यम् जीवस्य तथा च सति उपास्य गुणान्वयात् अन्यार्थनिर्दिष्टस्यापि जीवस्य यदि अन्यार्थे तत्र यस्य अर्थः कश्चित् भिन्नतया अर्थं कुर्वीत् चेत् जीवस्य उपास्यत्वं प्रसज्येत, तो तेन उपास्य भेदात् उपासनान्यत्वं च भवद् अभ्युपगन्तव्यम्। तो तत्र उपासना जीवस्य यदि ब्रह्मस्थाने जीवस्य ग्रहणं भवति, उपासना इति स्थाने अन्यायाः अपि कस्याश्चित् क्रियाया ग्रहणं स्यात् इति आशंका निवारणार्थं सूत्रं विवक्षितगुणोपपत्तेश्च। अस्य किञ्चित् भाष्यस्य प्रथमा पंक्तिः उद्घाट्यते। सत्यसंकल्पत्व सर्वकामत्वादीनां विवक्षितानां गुणानां ब्रह्मण्येवोपपत्तेश्च। विवक्षितगुणोपपत्तेश्च। तो जीवस्य उपास्यत्व निषेधे अग्रिमं सूत्रं प्रवृत्तं। तत्र हेतुः विवक्षितगुणोपपत्तिः। विवक्षितानां गुणानां विवक्षिताः गुणाः सत्यसंकल्पत्व सर्वकामत्वादि सत्यसंकल्प इत्यादि गुणानां आमामाम् शिवः बटुर्भूत्वा पार्वतीं व्यामोहयितुं यदानीं गच्छति तदानीं ऋजुनैव चक्षुषा तत्र शिवस्य दृष्टि शिवत्वे सति अपि तत्र ऋजुत्वे कस्मिन् वर्तते, कस्मिन् सर्गे वर्तते? पंचमे सर्गे अस्ति स्वामी। पंचमे। तर्हि पंचमे सर्गे विवक्षितगुणोपपत्तेश्च इति श्वः विचारयिष्यामः। विवक्षितगुणोपपत्तेश्च
जी किञ्चित् इदानीं शिवार्कमणिप्रियस्य चिदगनचन्द्रिकाया अग्रिमः श्लोकः विचार्यते। चिदगनचन्द्रिकायाः इदानीं तृतीयः चतुर्थः सर्गः चतुर्थः विमर्शः चलति। शब्दः विवक्षितगुणोपपत्तिश्च। एतावता किमासीत्? तद्धेतुविपदेशाश्च सर्वत्र प्रसिद्धोपदेशः। सर्वत्र प्रसिद्धोपदेशः। ध्वनिः न श्रूयते स्वामिचरणः। नम्यन्ते स्वामिचरणः। इदानीं इदानीम् आगतः स्वामिचरणः। चतुर्थे सर्गे चतुर्थे विमर्शे अज्ञाननाशपूर्वकम् एव अणुत्वं विनश्यतीति तन्त्रालं सिद्धान्तं विनेयजनोपकाराय प्रकटयन् मातरं स्तौति। अज्ञाननाशनपूर्वकम् अणुत्वं विनश्यति। अणुत्वम् आत्मनः नानात्वं किञ्चित्त्वं किञ्चित्कत्वं कादाचित्कत्वं तत्र और किं भवति किञ्चित् कर्तृत्वादि सामर्थ्यं तत्सर्वम् अज्ञाननाशनेन यद् अणुत्वं भवति आत्मनः विभुत्व प्रभुत्वादि ज्ञानं विना एव अणुत्वं प्रसज्यते। यद् येन यद् अज्ञानेन यद् जायते तस्य अज्ञानेन तज्ज्ञानेनैव विनश्यति इति तन्त्रागम सिद्धान्तं विनेयजनोपकाराय प्रकटयन्। ये विनेयजनाः भवन्ति ये चाव्यकूटौ प्रविष्टाः। महेश्वरायणगुप्तगीता विवरणे सर्वादौ वृत्तौ लिखति यत् केचन दुश्चाव्यकूटौ प्रविष्टाः अतिमन्दत्वात् ये जावयितुम् अर्थात् प्रबोधयितुं न शक्यन्ते। अन्ये भवन्ति ये कृतकृत्याः तेषां प्रश्चवस्य कश्चित् प्रयोजनं नावशिष्टं ते स्वतः कृतकृत्या ज्ञातगेया। ये अन्तर्वर्तिनः भवन्ति ते भवन्ति विनेयाः तेषाम् उपकाराय प्रकटयन् मातरं स्तौति।
पठ्यताम जी बॉबी भट्टे जी। सत्वजा श्रुतकलावधित्वया सत्वजा स्वतकलावधित्वया कालवन्निभुवना मरीचयः कालवन्दिभुवना मरीचि भक्षणाय जगतः प्रसारिता भक्षणाय जगतः प्रसादिता यल्लयान्निभिरणुत्तमुज्यति यल्लयान्निर्वृणत्वमुच्यते एकः प्रसारिताः तत्र वेदे वर्तते व्यूहरश्मीन् सम्मोहतेजो यत्ते रूपं कल्याणतमं पश्यामि। व्यूहरश्मिन् सत्वजाः श्रुतकलावधिः श्रुतकलायाः श्रुतिः श्रुतकलाः कति सन्ति? श्रुतसत्वजा श्रुतजगतः भक्षणाय कालवह्नि मरीचयः। सत्वजा श्रुत अर्थात सत्वजः अनुत्तरः और अनुत्तरम आरभ्य पृथ्वी पर्यन्तम और यद्वा सत्वजा श्रुतकलावधि कलायाः सन्ति पंचकलाः निवृत्ति प्रतिष्ठा इत्यादि कला पर्यन्तम यत्त्वया कालवह्नि भवति कालाग्निरुद्रः और भुवना मरीचया कालाग्निरुद्रम आरभ्य और शिव पर्यन्ता या मरीचयः रश्मयः त्वया प्रसारिता कथं प्रसारिता भक्षणाय जगतः प्रसारिता यतोहि कालान्तरेषु काल तत्र प्रपञ्चावच्छिन्न प्रपञ्चैकदेश स्थितया स्थितेन केनचित् प्रपञ्चस्य प्रपञ्चम् आत्मसात् कर्तुं न शक्यते। विश्वं तत् किं वर्तते प्रपञ्चस्य प्रपञ्चोत्तीर्ण एव प्रपञ्चम् आत्मसात् कर्तुं समर्थः। आत्मसात् नाम तत् विश्वस्य यत् अलङ्ग्रासः भवति स अलङ्ग्रासः केनचित् प्रपञ्चा अनवच्छेन प्रपञ्चोत्तीर्णेनैव तत् कर्तुं शक्यते। अत एव रश्मयः त्वया जगतः भक्षणाय प्रसारिता अर्थात जगतीं व्याप्य और तत् कालाग्नि शिवान्तं जगत् स्व अनुत्तरे रूपे आत्मसात् क्रियते। तो तत् आत्मसात् कर्तुमेव भवत्याः रश्मयः प्रसारिताः। यद्वा अश्रुतः अश्रुत इति पदस्य कश्चित् तत्र निगूढोऽभिप्रायः प्रतीयते। कालाग्ने भुवन वासिन्योः अश्रुताः भवन्ति तत्र बौद्धज्ञानेन सत्वजा श्रुतकलावधिः जगतः भक्षणाय कालवह्निभुवना मरीचयः प्रसारिता। तो कालवह्निभुवना कालवह्निना कालवह्नि कालाग्निरुद्रम् आरभ्य सत्वजाश्रुत अनुत्तर इत्यस्य भविष्यति। तत्र नियमतः कालवह्नि कालाग्निरुद्रेण सत्वजा अनुत्तरपर्यन्तं यत् भुवन जातं तो ता सर्वापि मरीचयः विमर्शरश्मयः त्वया प्रसारिता अर्थात विमर्शांशेन प्रकाशांशम् आत्मसात् कर्तुं जगतः भक्षणाय त्वया प्रसारिता। यल्लयात् यस्मिन् लीने सति नृभिः जनाः अर्थात धर्माः अणुत्वं विसृजन्ति अर्थात तेभ्यः ये तत्र अणुत्वं भवति ब्रह्मणः शुद्धविद्यायां भवति अणुत्वं। शुद्धविद्या नाम प्रलयाकले सकले प्रलयाकले विज्ञानाकले अणुत्वं भवति। प्रलयाकले विज्ञानाकल प्रलयाकल विज्ञानाकले मन्त्रे मन्त्रमहेश्वरे तत्र भवति उत्तरोत्तरम् एतेषां प्रहाणं मायीयम् और अपरं किं भवति कार्वणम् एतेषां मलानां प्रहाणं भवति। किन्तु आणवं मलं भगवत्याः या विमर्शरश्मयः श्रद्धप्रपञ्चम् आत्मसात् कर्तुं प्रसार्यन्ते ताभिः ताः जगतः भक्षणाय नाम अलङ्ग्रास इत्यादि रीत्या आत्मसात् कर्तुं प्रसार्यते और तत्र कालाग्निरुद्रः लयमेति यस्य
कालाग्निरुद्रः जगतीम आत्मसात भस्मसात कृत्वा भगवत्यां लयमेति। तो तस्मिन् महालये नक्तं महा भूमि महाभूमिलये श्मशाने तत्र लयः यत्र प्रविलीनं भवति विलीयते चक्रगणेन साकं तत्र मरीचीनां जगतीं प्रविलाप्य स्वस्मिन् संहृत्य अपि मरीचयः यत्र प्रविलीयन्ते तत्र यदि जनाः कश्चित् अणोः साधकः योगी वा तत्र लयं प्राप्नोति तेन लयम् अनुसन्दधते तेन लयेन तस्य अणुत्वमलं आणवमलं येन स आत्मनः संकुचितत्वं किंचित ज्ञत्वं किंचित कर्तृत्वं भावयति तत्तत्र उज्यते अर्थात विसृज्यते सतु सर्वविधान अणुवत्र टीकाकारेण अणुभिराणवमायीय कर्मणमलान् विनाश्य स्वात्म स्वरूपं चिदानन्दमयत्वं लभ्यते। अस्य अर्थः स्पष्टं भवति। जी हाँ। एवं विगे त्वया सत्त्वजातश्रुतकलावथि सत्त्वजातश्रुतः अनुत्तरस्य अत्र कश्चित् सङ्केतः वर्तते। सत्त्वजातश्रुतकलावधि जगतः भक्षणाय कालवह्निना कालाग्निरुद्रेण मरीचयः प्रसारिता यदा च बौद्धज्ञानेन बौद्धम् अज्ञानं विनाश्य अज्ञानान्धकाराभिमानं प्रलीनं जायते तदा निर्भिरअणुत्वम् उच्यते। तत्र अणुत्वं बौद्धज्ञानेन पौंस्नज्ञानेन वा भवति इति बौद्ध यत्र बौद्धम् अज्ञानं बौद्धं तत्र बौद्धज्ञानेन अणुत्वं विनश्यते निर्भिरअणुत्वम् उच्यते। अधुना व्याख्यानं पदानाम् आवश्यकम् इति कृत्वा व्याख्यायते। सत्वं लघुप्रकाशकम् इति सांख्यकारिकावचनानुसारेण सत्वं लघुप्रकाशकं सत्वगुणेन प्रकाशकं ज्ञानं जायते तर्हि सत्वं सत्वजातश्रुतकलावथिः श्रुतकला अधुना सत्वं लघुप्रकाशकं तेन तदेव सत्वाद् जातं सत्वजं ज्ञानं तेन श्रुतादिष्टज्ञाता या अज्ञानकला तदवर्हित्वया देव्याः कालाग्निरुद्रभुवनवासिन्यो मरीचयः तीक्ष्णविनाशिका शक्तया एव मरीचतया उपमिताः। तर् मरीचयः रश्मयः भवन्ति तो रश्मिभिः व्याप्य यथा अग्निः तत्र इदमकाष्ठादीन् आदौ व्याप्नोति तदनन्तरं तान् दहति तदनन्तरं भस्मसात् करोति तदनन्तरं स्वयम् उपशाम्यते। तो यह तत्र कार्यं नाशयित्वा कारणे कारणतया यो अवस्थितः तत्र यः अणुः यः जनाः साधकाः भक्तः पूर्वमेव चित्तं समादधाति तत्र चित्तलयं करोति तत्र तस्य अणुत्वम् और भंग्या अणुत्वे अपगते अणुत्वे तत्र मायीयं कर्मणम् अपि मलम् अंजसैव विनश्यते। जगतो लोकस्य संसारस्य वा भक्षणाय विनाशाय अभिमानप्रशमाय पूर्वोक्ता विघ्नकारिण्यो मरीच्याख्या शक्तयः प्रकारिताः व्यापकरूपेण सर्वत्र नियोजिता यासां विरोधिमरीचीनां लयात् प्रशमात् स्वरूपज्ञानोबलविद्यानृभिः चेतनानुभिः अणुत्वम् आणवमलमुज्यते त्यज्यते यद्यपि शिव एव गृहीतपशुभावः इति शिवः किं भवति स्वभाव प्रच्छादनपटुः शिवस्य स्वभावतः एव स आत्मनः वैभवम् आच्छाद्य अणुत्वं मायीयप्रमातृत्वं शून्यप्रमातृत्वभावं प्राप्नोति। तो आत्मनः यद्यपि शून्यप्रमातृत्वभावं प्राप्तः तर्हि अपि स आत्मनः शिवत्वं न विस्मारयति। परमार्थसारोक्तिक्षा शिव एव गृहीतपशुभावः शिवः स्वयमेव स्वेच्छया करणेन प्राणिनाम् अनुजिघृक्षया चिक्रीडिशया स्वरूपगोपनधिया च वा तत्र स्वेच्छया करणेन स्वरूपगोपनधिया वा स्वीयं नैसर्गिकं विभुत्वम् अपहाय गोपायित्वा वा स्वेच्छावकल्पितसङ्कोचं गृहीत्वा अणुत्वं गृह्णाति शिव एव स्वयम् अनुभावं प्राप्नोति।
तेन अणुत्वस्य शिवसङ्कल्पजन्यत्वेन तन्निवृत्तिरपि शक्तिपातपर्यायानुग्रहकृत्येनैव जनिष्यते। यदि साक्षात् शिवः स्वात्मानं अनुभवं गृह्णाति अणुत्वं प्राप्तः तो तर्हि तस्य यदि शिवस्य अप्रतिहतसङ्कल्पत्वात् शिवेन यत् आसादितं तत् येन केनापि नाशितुं न शक्यते। तो चिराय अणुः अणुत्वम् एव अनिर्मोक्षप्रसङ्गः स्यात्। तो उच्यते अनुग्रहस्य अहैतुकत्वात् शक्तिपात पर्याय अनुग्रहकृत्येनैव तस्य निवृत्तिर्भवति। नेतरेण जपव्रतोपासादिचर्याशतेन अनुग्रहस्य अहेतुकत्वात् शिवसङ्कल्पजन्यत्वेन अणुत्वं निवर्तते। तत्तनुत्वं कथं निवर्तते? शक्तिपात अपरपर्याय अनुग्रहकृत्येनैव जनिष्यते। शक्तिपातेन एव अणुत्वम् अर्थात् अणुत्व तत्र पाशः अणुत्वापादकः पाशः विच्छिद्यते शक्तिपातेन। शक्तिपातः भवति परमेश्वरस्य अनुग्रहः, अनुग्रहेणैव भवति। तत् पुरुषो व्यापारतन्त्रेण जपव्रत उपवासादिचर्याशतेन तन्न भवति अनुग्रहस्य अहेतुकत्वात्। कथञ्चिदासाद्य ईश्वरसमेशब्दस्य दास्यं जलस्याप्युपकारम् इच्छति। तो कथञ्चित् परमेश्वरेणैव यमेवैष विवृणुते तनुं स्वां। तत्र केनापि पुरुषयत्नेन जपव्रतोपवासचर्याशतेन अपि तत् अनुग्रहपात्रता उत्पादयितुं न शक्यते। अनुग्रहस्य अहेतुकत्वात् प्रयत्नशतेनापि शिवत्वं नावाप्यते। तथापि उपायभ्रातस्य नैरर्थक्यं न शङ्कनीयम्। बलदेवाचार्यस्तु आशङ्कते चित्तशुद्धिद्वारा आराध्यस्य पावनाय तदावश्यकत्वात्। तो चित्तशुद्धिः हरिभक्तिः शिवभक्तिः तो स्यादेव तावत्। उपायजालेन चित्तैर्नैर्मल्यं जन्यते। प्रोक्तम् उत्पलाचार्येण उपायजालं न शिवं प्रकाशय तत्र उपेयत्वाभावात् उपायसाध्यत्वाभावात् उपेयस्य तत्र उपायजालेन शिवः न प्रकाश्यते स्वप्रकाशत्वात्। किं भवति? चैत्यनैर्मल्यं जन्यते। घटेन किं भाति सहस्रदि तत् चित्ते निर्मले चित्ते शुद्धान्तःकरणवतां दीक्षादिनो ये शुद्धान्तःकरणेन शिवः प्राप्यते अशुद्धान्तःकरणवता न प्राप्यते इत्यपि कार्मणम् एव मलु। शुद्धाशुद्धवासनामयत्वं भवति कार्मणं मलु। भिन्नवेद्यप्रथात्वं भवति मायीयम् और अणुत्वम् आत्मनः संकुचितत्वभ्रमः भवति आणवं मलु। अतश्चित् प्रकाशावाप्तये बौद्धज्ञानविलयः परमावश्यकः। बौद्धज्ञानविलयः बौद्ध अज्ञानविलयः इति पदच्छेदः स्यात्। बौद्धज्ञानं बुद्धिसन्निविष्टं ज्ञानं यद्भवति परिच्छिन्नम् अपरप्रमात्रत्वं तस्य प्रविलापनं परमावश्यकः। अकिञ्च अत्र शैवशाक्तदर्शने शिवो द्वारः शक्तिः, शिवद्वारी और शक्तिः द्वारं। शक्तेः प्रापकत्वं शिवस्य प्राप्यत्वं। शक्तिद्वारकतयैव शिवज्ञानं लब्धुं शक्यते। शक्तिना तत्र शक्तिः अपि शिवस्य परमदृक् शिवमात्र विषयः। शक्त्यन्तरवर्ती शक्त्यां कस्मिंश्चित् देशे अन्तर्भूतेन शक्तेः कात्स्नेन शक्तिः साक्षात्कर्तुं न शक्यते। शिवेनैव शक्त्याः शक्तिः स्वरूपं कात्स्नेन अवलोक्यते परमशिवदृङ्मात्रविषये। शक्त्या च पुनः शिवः एव स्वात्मा भेदेन अभ्युपगम्यते। कश्चित् तृतीयः अणुः स्यात् चेत् स शक्त्या उपकृतः शिवभावं प्राप्यते। संविदेवनः स्वरूपो तदुक्तम् अभियुक्तैः स्वरूपोपगमे संविदेवनः शाक्तानां शैवानां वा शरणम्। तो तत्र शाक्तानां शैवानां वा शरणं किं? स्वरूपोपगमे संविदेव स्वसंविदाकारतया अवस्थितिरेव विश्रान्तिरेव अस्माकं शाक्तानां शैवानां वा शरणम्। अज्ञानस्य शुद्धविद्योदयात्
लयेन अणुत्वनिवृत्तिपूर्वकम् आत्मसंवित् उपलब्धुम् अर्हा इति अत्यार्थ सारसंक्षेपः। आगतम् अस्य किमपि भावः स्पष्टं भवति? यल्लयादस्य पदसङ्गतिः एवं क्रियते। जगतः जगतः भक्षणाय या मरीचयः त्वया प्रसारिता, कीदृशस्य जगतः भक्षणाय सत्वजात अनुत्तरम् आरभ्य और कालाग्नि रुद्रपर्यन्तस्य पर्यन्तानां भुवनानां दाहे एतेषां कालाग्निकोटिरुचिमम्ब षडध्वशुद्धौ अस्य आप्लावनेषु भवति ममृतौघवृष्टि। कालाग्निकोटिम् आरभ्य ये भगवती कीदृशी भवति? षडध्वशुद्ध्यर्थं षडध्वशुद्ध्यर्थी एव शुद्धिः एव भवति षडध्वातीतत्व। षडध्वातीते अनुत्तरे विश्रान्तिरेव षडध्वशुद्धिः। कालाग्निकोटिरुचिमम्ब षडध्वशुद्धिः आप्लावनेषु भवति अमृतौघवृष्टिः। अमृतौघवृष्ट्यात्यादिप्रसङ्गः अग्रे भविष्यति। श्यामां घनस्तनतटां सकलीकृतौ च ये कृष्णमभिगृहीत भुवनानि चण्डिके तत्र भवति कालाग्निकोटिरुचिमम्ब षडध्वशुद्धौ आप्लावनेषु भवति ममृतौघवृष्टिं श्यामां घनस्तनतटा कालाग्निकोटिरुचिमम्ब षडध्वशुद्धौ आप्लावनेषु भवति ममृतौघवृष्टिं श्यामां घनस्तनतटां सकलीकृतौ च। सकलीकरणानन्तरं ध्यायन्त एव जगतां गुरवो भवति। तो ये अणुत्वं विसृज्य किं भवति? अणुत्वं यैः अणुत्वम् उज्झितं ते तु तद्भावं प्राप्ताः, ते शिवत्वं प्राप्तानाम् एव तावत् गुरुत्वं भवति। तो एषां ध्यायन्त एव जगतां गुरवो भवन्ति। एवं विधां भवतीम् और भङ्ग्या स्वात्मानमपि ध्यायमानाः गुरवः भवन्ति। तैव पाशच्छेदे मलापसारणे मलप्रहाणे पाशच्छेदे और शिशुं शिवसद्भावं प्रापयितुं समर्थाः भवन्ति। अन्यथा अणोः केनापि तत्र व्रत जप उपवासादिभिः अणोः कृतकृत्यता न सम्भाव्यते। तो इति त्रयाणाम् 80, 81, 82, 83 श्लोकानाम् अन्योन्यसम्बन्धः वर्तते। तत्र प्रथमे स्पष्टे सति द्वितीये तृतीये सुकरतया अवगतिः। तृतीयानां प्रथमद्वितीयस्य तृतीयस्य च सुकरतया अवगतिः स्यात्। ओम नमोऽहं पदार्थाय लोकानां सिद्धिनां सत्यविषये सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततम् पंचकृत्य विधायिने चिदानन्दं स्वात्मा परमार्थावभाष। षण्मन्ते स्वामी जी। नारायण। प्रणाम स्वामी जी। षण्मन्ते ओम नमो नारायण।